संस्कृत मुद्गल पुराण खंड 9 योगचरितम अध्याय 13वा चित्तभूमी निरोधेन क्षेत्रज्ञ ज्ञान योगम. श्री गणेशाय नमः. दक्ष उवाच क्षेत्रं वद महाभाग क्षेत्रज्ञं च तयोपरं सर्वंगं ब्रह्म यत्प्रोक्तं येन ज्ञानं तयोर्भवेत्. मुद्गल उवाच देहं क्षेत्रमयं विद्धि देहि क्षेत्रज्ञमञ्जसा तयोर्योगे महद्ब्रह्म स्वत् उत्थानसंज्ञितं भूतानि पञ्चतन्मात्रा पञ्चज्ञानेन्द्रियाणि तु कर्मेन्द्रियाणि पञ्चैव वायवः पञ्चदेवताः इन्द्रियाणां दशैवापि द्वेष इच्छा धृतिस्तथा अव्यक्तं चेतना दुःखं सुखं मोहनमेव च चित्तं बुद्धिः स्थूल सूक्ष्मे कारणं चतुरीयकम् एतेषां योगभावे यत् क्षेत्रं तत् कथितं बुधैः सदैकभावरूपश्च भेदैः संवर्जितः परः क्षेत्रज्ञः क्षेत्रमास्थाय सर्वान्तर्यामितां दधे. तयोर्योगे परं ब्रह्म दृश्यादृश्यविवर्जितं दृश्यादृश्यमयं पूर्णं बोधरूपं प्रजापते स्थूलसूक्ष्मसमात्माख्यैर्भावैर्माया विशेषतः क्षेत्रज्ञं मोह्यस्वाधीनं करोति नित्यमादरात् चतुर्भेदैर्विशेषेण मोहितोऽत्यन्तमेव सः अहं देवस्वरूपाख्यो मन्यते सततं मुधा ततः क्षेत्रस्य भोगार्थं नानाकर्मपरायणः त्रिगुणेषु भ्रमेणैव भ्रमतेऽहं ममात्मकः ततस्तमो गुणं त्यक्त्वा राजसं धारयेन्नरः राजसं च ततस्त्यक्त्वा सात्विकः सम्भवेत् क्रमात् ततस्तुरीयमाश्रित्य गणेशं स भजेत् परम् सर्वंगं पंचमं साध्यं ब्रह्मीभूतो भवेन्नरः इह सौख्यप्रदं यच्च कर्म संजायते सदा पापरूपमयं तेन ज्ञायते न कदाचन देहभोगकरं पूर्णं शिष्णोदरपरायणं तापसं तद्विजानीहि चान्ते नरकदं भवेत् तत्र तामससंयुक्ता भुक्त्वा दुःखं महाद्भुतं पुनरोगादिसंयुक्ता भवन्ति नीचयोनिषु काणमुकादिदोषैस्ते संयुक्ता पापचेतसः दरिद्रादिसमायुक्ता भोगैर्हीना भवन्त्यपि पुनः पापसमाचारा भवन्ति यदि मानवाः अन्ते यमस्य गेहे ते नरकस्थाः पुनः पुनः अतस्तमो गुणस्थं स्वभावं त्यक्त्वा च मानवाः धर्मार्थ धृतिसंयुक्ता यतन्ते दैवयोगतः विद्धि
विद्धि राजसगं भावं नरा भुवि सकामकं सततं कर्म कुर्वन्ति भोगदं धर्मसंयुताः वासनासंयुतं कर्म स्वधर्मस्थं भवेत् किल तदेव राजसं विद्धि नानाभावगतं परं राजसाः सर्वभोगं तु भुक्त्वा पुनः पतन्त्यपि इह ये यादृशं कर्म कुर्वते तादृशं फलम् अथवा स्वल्पभावेन कृतं राजससंभवं कर्म तेन नरा भूमौ भवन्ते तत्क्षणात् पुनः तथा विविधास्ते ते योनिषु संभवन्त्यपि नीचोच्चासु विशेषेण जन्ममृत्युपरायणाः राजसानां प्रजानाथ नरको नैव विद्यते स्थावरं जङ्गमं क्षित्वा भवन्ते जन्मसंयुताः तत्र दुःखं सुखं नाना भुञ्जते नात्र संशयः एवं राजसगं सर्वं कथितं ते समासतः अतः परं प्रवक्ष्यामि सात्विकं कामवर्जितं स्वधर्मस्था जना विद्धि तत्कुर्वन्ति निरन्तरं ब्रह्मार्पणतया यद्यद्भवति कर्मधर्मजं नानाविधं परं तत् सात्विकं विद्धि मानद तेन शुक्लगतिं क्षित्य गच्छन्ति मोक्षमञ्जसा अतः सत्त्वगुणेनैव युक्ता भवन्ति मानवाः अतः पुरं तुरीयं ते कथयामि समासतः रसहीनस्वभावेन चित्तं देहसमन्वितं तदा भवति चेत्तुर्यं कर्मं संजायते परं नानाविधं जगत्सर्वं ब्रह्माकारं न संशयः यद्यत्तेन कृतं कर्म तदेव ब्रह्मदं भवेत् स्तुतिर्निन्दादिकं किञ्चिन्नैव तत्र प्रकीर्तितं देहभक्तादिकं दक्ष नैव तुर्ये प्रतिष्ठितं ब्रह्मणि समभावेन वर्तते सर्वदा स्वयम् अन्तरे सर्वभावेषु पश्यति विश्वरूपिणं तदा तुर्यगं कर्म क्वचिद् भवति नान्यथा एवं सर्वसमत्वेन यद् भवेत् तत्तुरीयकं कर्म प्रारब्धयोगेन ब्रह्मणो रसभावतः अन्ते स्मितामयेतेन लीनो भवति मानवः महाकारणभावेन भवेत् त्रिगुणचालकः अतः परमहं कर्म कैवल्यं कथयामि ते निषेधविधिहीनं यद्भवते कर्म स्वेच्छया ब्रह्मभूयमयं विद्धि पञ्चमं योगिसम्मतं कर्तां देहो न सन्देहस्तुरीयं प्रेरकं मतं कुतस्तत्र त्रवस्थाख्यं तुरीयं वर्तते परे चतुर्विधं येन सृष्टमिदं सर्वं स्वलीलया स एव कर्तृभावेन कारयितृप्रभावतः तत्र तिष्ठति कोऽहं तु कुतो ब्रह्म विचारतः नाहं नरो न वै ब्रह्म मया साध्यं निरन्तरं भ्रान्त्या सर्वं न सन्देहो दृश्यते मायया मयि स्वेच्छया खेलति ब्रह्म चतुर्भेदमयं परं
शुभाशुभं तस्य नास्ति वृता हन्तां त्रजेन्नरः अनेना अनेनानुभ अनेना अनेनानुभवेनैव शान्त्या संवर्तते नरः रसं सर्वत्र सन्त्यज्य ब्रह्मणो रसधारकः एवं चतुर्विधे भावे स्थितं देहि स्वरूपकं देहभ्रान्तिविहीनं तत्कृत्वा सोऽहं परो भवेत् एवं क्रमेण योगीन्द्रो भवेद्योगान्नरोत्तमः कथितं विस्तरात् सर्वं क्षेत्रक्षेत्रज्ञसाधकम् अथ वर्णाश्रमाचारं शृणु सर्वसुखप्रदं येन धर्मार्थकामांश्च लभेन्मोक्षं नरोत्तमः चित्तेन्द्रियाणि वश्यानि क्षमार्जवत पांसि च शौचं श्रुतिस्मृतीनां वै ज्ञानं यत्र प्रतिष्ठति वेदाधारविहीनं यत्र करोति कदाचन सदा ब्रह्मपरो यस्मात् ब्राह्मणः स च संस्मृतः शौर्यं दाक्ष्यं तथा दार्ढ्यं युद्धे सम्मुखता सदा शरण्यरक्षणं नित्यं प्रभुत्वं दण्डधारणं धृतिक्षात्रं सदा तेजश्चित्तमौदार्यसंयुक्तं सुनित्यापालनं पञ्च कर्मयुक्तः स बाहुजः क्रयविक्रयको नित्यं वस्तूनां भूमिकर्षणं गवां पालनकं त्रेधा कर्मयुक्तः स वैश्यकः त्रिवर्णसेवनं दानं नात्र मंत्रं जपेत् परं पुराणश्रवणं क्षौद्रं कर्म पौराणिकं द्विजात् अन्त्यजानां पुराणोक्तं कर्म विप्रमुखोद्गतं नैव शूद्रसमं चान्यदस्पर्शत्वं द्विजादिषु कृतोपवीतको विप्रः क्षत्रियो वैश्य एव यः वेदादिकं समभ्यस्यन् ब्रह्मचर्ययुतो भवेत् भिक्षाशनो भवेन्नित्यं गुरोराज्ञावशानुगः गायत्रीं सञ्जपेन्नित्यं त्रिकालेषु च रोमधृक् सायं प्रातश्च जुहुयात् हविर्नित्यं जितेन्द्रियः षोडशाब्दं द्वादशाब्दं ब्रह्मचर्यं चरेत् परं पञ्चयज्ञपरो नित्यं नैमितं स च माचरेत् कृतदारः प्रजार्थं स ऋतुगामी भवेत् गृही स्त्रीसङ्गं सम्परित्यज्य स्त्रिया युक्तो वसेद् वनं वन्येन समकर्माणि कुर्यान्नित्यं तपः परं न खलोमयुक्तश्चैव न ग्रामेषु प्रवेशयेत् कुर्यादेवं वानप्रस्थो वायुभक्षादिकं चरेत् मनसापि स्मरेन्नैव स्त्रीसङ्गं न्याससंयुतः चित्तनिग्रहसंयुक्तो भिक्षाशी सततं नरः कपर्दिकादिकं किञ्चिन् स्पृशेत् स कदाचन ब्रह्मणि ब्रह्मभूतस्त्वं तदर्थं क्षमयेत् सदा एवं संन्यासकं कृत्वा सदा तिष्ठेद्यतात्मवान् मुक्तिमार्गमयं शास्त्रं स्पृशेन्नान्य
विनिश्चितम् वर्णाश्रमविहीनश्रोद्योगी पञ्चमगः स्मृतः विधिनिषेधहीनः स यथा विनायको भवेत् एतत्ते सर्वमाख्यातं स्वधर्माचरणादिकं येनैव प्राप्यते योगो नरेण ब्रह्मदायकः। दक्ष उवाच धर्मार्थकाममोक्षाणां स्वरूपं वद मानद ब्रह्मीभूतस्य भिन्नं मे भ्रमनाशकरं परं केचिद्धर्ममहाश्रेष्ठमर्थं कामं तु मोक्षकं परात् परं वदन्त्येव ब्रह्मभूयं तथा परे। मुद्गल उवाच धर्मेण ब्रह्मलोकश्च लभ्यते मानवैः परः ब्रह्मा सर्वसमानश्च स्वधर्मख्यः प्रकीर्तितः अर्थः समर्थभावाख्य ईशलोकप्रदायकः ईश्वरान्न समर्थोऽन्यः पश्च ब्रह्माण्डमण्डले कामो भोगात्मकः प्रोक्तो विष्णुलोकप्रदायकः स लक्ष्मीपतिराख्यातो नानाकामप्रदः प्रभो मुक्तिः सौरात्मिका प्रोक्ता सूर्यः पुरुष उच्यते शुक्लमार्गधरः पूर्णः साक्षात् साक्षी वसुः ब्रह्मीभूतमयः प्रोक्तः स्वानन्दः पूर्णयोगदः वदन्ति न परं लोकं स्वानन्दाद् वेदवादिनः अन्यच्छृणु प्रजानाथ पञ्चैते योगदायकाः योगार्थवाचकाः सर्वे तत्र भेदं वदाम्यहं योगधर्मेण योगश्च लभ्यते मानवैः परः न योगादपरः श्रेष्ठस्तेनार्थो यं प्रकीर्त्यते योगकामेन योगोऽयं लभ्यते सर्वभावतः मायाणां वर्णं त्यक्त्वा मोक्षयोगः प्रकीर्त्यते ब्रह्मणि वेदेषु कथितं नात्र संशयः तत्र योगेन योगीयो ब्रह्मभूतः स वै स्मृतः धर्मार्थकाममोक्षाख्या योगशास्त्रे विशेषतः भिन्ना मायामयः प्रोक्ता ब्रह्मीभूतस्तु पञ्चमः ब्रह्मणि ब्रह्मभूतो यो योगी एव स उच्यते न भिन्नः सर्वथा तस्माद् ब्रह्मणो ब्रह्मगः परः। ओम तत्सदिति श्रीमदान्ते पुराणोपनिषदि श्रीमन्मौद्गले महापुराणे नवमे खण्डे योगचरिते मुद्गलदक्षसंवादे योगामृतार्थशास्त्रे चित्तभूमिनिरोधेन क्षेत्रज्ञानयोगो नाम त्रयोदशोऽध्यायः इति योगगीतासूपनिषत्सु सुगमासु नवमोऽध्यायः।